सर्वेषां स्वागतम्। आरम्भः अस्ति। व्यासं वसिष्ठनप्तारं शक्तेः पौत्रमकल्मषं पराशरात्मजं वन्दे शुकतातं तपोनिधिम्। वागर्धाविव सम्पृक्तौ वागर्धप्रतिपत्तये जगतः पितरौ वन्दे पार्वती परमेश्वरौ। वन्दे पार्वती परमेश्वरौ। भवतु। वयं तैत्तरीय उपनिषत् पठन्तः स्मः। तत्र विभागत्रयम् आसीत्। तत्र शिक्षावल्ली, आनन्दवल्ली, भृगुवल्ली इति। शिक्षावल्ली इत्यत्र गुरु शिष्ययोः तत्र सम्भाषणं ज्ञानस्य विषये कथं शिक्षा अवगन्तव्या, गुरु शिष्ययोः सम्बन्धः कथं भवेत्, कीदृशं भवेत्, प्रार्थना अपि कीदृशी भवेत् इत्यादिकं तत्र वयं दृष्टवन्तः। किं कथम् अवगन्तव्यम् अध्ययनस्य विषये इति। आनन्दवल्ली इत्यत्र आनन्दस्य सोपानानि तत्र वयं दृष्टवन्तः। शारीरिक आनन्दं, प्राणिक आनन्दं, मानसिक आनन्दं। शारीरिक आनन्दं तदेव अन्नमयकोशः इति खलु। तदेव अन्नमय, प्राणमय, मनोमय, विज्ञानमय, आनन्दमय एवं पञ्चविधाः कोशाः सन्ति। तदु उपरि यदस्ति ब्लिस् इति प्रायः आङ्ग्लभाषायां वक्तुं शक्यते इति वयं चिन्तितवन्तः। परमानन्दः यः अस्ति तत् सूचितवन्तः, ज्ञापितवन्तः। कथं तत् सम्पादनीयं, प्रति कोशे अपि फिसिकल्ली, वैटल्ली, मेण्टल्ली and above all this किल इतोपि उपरि तत्र ओवर् मैण्ड्, प्रायः मैण्ड्स् भवन्तः जानीयुः। इन्ट्यूटिव् मैण्ड् इति, ओवर् मैण्ड् इति, सूपर् मैण्ड् इति, सुप्रामेण्टल् इति, एवं विभागाः सन्ति इति आङ्ग्लभाषायां वदति। तर्हि इदानीं भृगुवल्ली मध्ये किं वदन्ति इत्युक्ते, अहम् एवम् अवगतवती इत्युक्ते एतावता थियरी उक्तवन्तः शिक्षावल्ली, आनन्दवल्ली। तत् द्वयोः अनुभूतिः प्राक्टिकल् दर्शयन्ति वा इति अत्र इति भाति मम। किमर्थमित्युक्ते भृगुः ऋषिः, तस्य पितुः सकाशात् सः किं ज्ञातवान्, कथं ज्ञातवान्, किम् अवगतवान्, किम् अवगन्तव्यं, कस्य कृते प्रयत्नः करणीयः, एकं सुप्रीं स्थानं प्राप्तव्यं, ब्रह्मस्थानम्। अन्यदपि स्मरन्तु सर्वेपि, ब्रह्मा विष्णु महेश्वरः इति त्रयः उक्तवन्तः। त्रयाणाम् उपरि यः अस्ति सः अपि ब्रह्मा इत्येव वयं वदामः। सः ब्रह्मा भिन्नः। अतः संस्कृते ब्रह्मा इति शब्दमस्ति, ब्रह्मम् इत्यपि शब्दमस्ति, ब्रह्मन् इत्यपि शब्दत्रयमपि उपयोगं कुर्वन्तः भवन्ति कृपया। अतः एतत् अस्माभिः भाषया सह अपि किञ्चित् ज्ञातव्यः विषयः। अतः भगवद्गीतायामपि तत्र ब्रह्मविद्यायाम् इति वयं पठामः, योगशास्त्रे कृष्णार्जुनसंवादे इति खलु। का सा ब्रह्मविद्या इत्युक्ते तेषु सर्वेषु अपि उपरि यदस्ति तत् तां विद्यां ज्ञातुं वयम् इच्छामः, प्रयत्नं कुर्वन्तः स्मः। अस्तु, अत्र भृगुवल्ली इत्यत्र अत्र आनन्दवल्ली इत्यत्र प्रप्रथमः तत्र मन्त्रः यः आसीत्, एतत् वयं पूर्वमपि पठितवन्तः। तत् इतोपि शिक्षावल्ली अपि गुरुशिष्ययोः, तेन एतत् भृगुवल्ली अपि आरम्भः भवति। तदेव हरिः ओम् सहना भवतु, सः
नौ भुनक्तु सह वीर्यं करवावहै तेजस्विनावधीतमस्तु मा विद्विषावहै। ओम शांति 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 इति। अत्र सर्वमपि नौ ना इति नावा इति सन्धिं कृत्वा द्विवचनं सर्वत्र भवति। तदपि किञ्चित् अवगन्तव्यम्। न इति न भवतु इति तदपि अस्ति, द्विवचनप्रयोगः अधिकतया करवावहै इत्यादिकं। किमर्थं च गुरुः शिष्यः द्वौ एव इति कृत्वा। अस्तु, अत्र भृगुवल्ली इत्यत्र प्रप्रथमः मन्त्रः। भृगुर्वै वारुणिः वरुणं पितरम् उपससार अधीः भगवो ब्रह्मेति तस्मात् एतत् प्रोवाच अन्नं प्राणं चक्षुश्रोतं मनोवाचमिति तं होवाच यतो वा इमानि भूतानि जायन्ते येन जातानि जीवन्ति यत् प्रयन्ति अभिसंविशन्ति यत् प्रयन्त्यभिविशंसन्ति तत् विजिज्ञासस्व तत् ब्रह्मेति स तपोतप्यत स तपस्तप्त्वा इति प्रथमः अनुवादः। इत्युक्ते अत्र किमस्ति पदविभागम् एकवारं पश्यतु। भृगुः वै वारुणिः वरुणं पितरम् उपससार। वरुणः इति पिता, वरुणस्य पुत्रः वारुणिः, सः एव भृगुः। उपससार समीपं गतवान्। अधीः भगवः ब्रह्म इति तस्मै एतत् प्रोवाच अन्नं प्राणं चक्षुः श्रोत्रं मनः वाचम् इति तं ह उवाच यतः वै इमानि भूतानि जायन्ते येन जातानि जीवन्ति यत् प्रयन्ति अभिसंविशन्ति तत् विजिज्ञासस्व तत् ब्रह्म इति सः तपः अतप्यत सः तपः तप्त्वा इति पदविभागः। तात्पर्यं किम् इत्युक्ते अत्र वरुणस्य पुत्रः वारुणिः यः एव भृगुः इति वदामः, सः मम कृते ब्रह्मविद्यां पाठयतु इति पितरं पृष्टवान्। अतः ब्रह्मविद्यां ज्ञातुं पूर्वं किञ्चित् ज्ञानम् आवश्यकम् इति अत्र पिता वदन् अस्ति। पूर्वं किं ज्ञातव्यम् इति वदति इत्युक्ते अन्नं प्राणं चक्षुः श्रोत्रं मनः वाचम् एतेषां सर्वेषां ज्ञानम् आवश्यकम्। ततः एव ब्रह्मज्ञानं ब्रह्मविद्यायाः ज्ञानं भवान् प्राप्तुं शक्नोति इति पिता वदति। अतः तपः तप्त्वा भवान् प्रथमम् एतत् ज्ञानं सम्पादयतु इति। अत्र अस्माभिः किम् अवगन्तव्यम् इत्युक्ते अन्नं परब्रह्मस्वरूपमिति वयं जानीमः। अस्माकं गृहे ज्येष्ठाः परम्परया वदन्ति, किन्तु अत्र इतोपि विशेषरूपेण अपि वयं साक्षात् उपनिषत् वचनं वयम् अद्य पश्यन्तः स्मः। अन्नम् अनन्त तत्र प्राणं चक्षुः इत्युक्ते नेत्रं श्रोत्रम् इत्युक्ते कः अर्थः? एतत् सर्वं वयम् अन्नं यदि स्वीकुर्वन्तः स्मः तदा चक्षुः यत्र उपयोगः भवति, तदा श्रोत्रं यत्र उपयोगः भवति, तत् मनः वाक् एतत् सर्वं वयं यदा उपयोगं कुर्मः तदा अस्माकं विचारः भवतु। किं भवतु? इदानीम् एतेन सह अहं यत् करोमि एतत् मम
ब्रह्म विद्या ज्ञानं सम्पादयितुम् उपयोगः भवति वा तावता श्रद्धया अस्माभिः अन्नस्वीकरणं वा यत् पश्यामः तस्य दर्शनं वा यत् शृणुमः तत् वा यत् वदामः तत् वा मनसि यत् चिन्तयामः तत् वा एतत् सर्वमपि यत् वदामि यत् चिन्तयामि यत् पश्यामि एतत् सर्वं मां ब्रह्मविद्यापर्यन्तं नयति वा इति विचारः आवश्यकः किमर्थम् इत्युक्ते एतेषां ज्ञानं प्रथमम् आवश्यकम् इति अत्र भगवान् एव अत्र वदति अत्र प्रतिपदार्थस्य प्रयत्नं कुर्मः वारुणिः इत्युक्ते वरुणस्य पुत्रः भृगुः ऋषिः भृगुर्महर्षिः पितरं वरुणम् उपससार पितुः वरुणस्य समीपम् आगतवान् भगवः इति उपनिषत् भाषा एषा संबोधनं करोति ओ पूज्य पिता तातः इति ब्रह्म इत्युक्ते ब्रह्मस्वरूपम् अधीः इत्युक्ते अध्यापयतु अधीः इति मध्यमपुरुषे एव अत्र प्रयोगः अध्यापयतु माम् इति सः वदति एतत् वाक्यं पुत्राय तत्र इत्युक्ते भृगुः निमित्तं प्रोवाच पिता उक्तवान् कः पिता वरुणः उक्तवान् किं वदति अन्नम् इत्युक्ते देहम् अन्नेन किं भवति देहस्य अस्तित्वं भवति स्थितिः भवति प्राणं प्राणः चक्षुः नेत्रं श्रोत्रं कर्णः मनः मनस् वाचं वाक् इति एते सर्वे अपि ब्रह्म उपलब्धौ साधनानि तत् रेड् लैन् कृत्वा लिखतु एतानि ब्रह्म विद्यां प्राप्तुं ब्रह्मस्थानं साधयितुम् एतानि साधनानि तत् साध्यं भवेत् इत्युक्ते एतेषाम् आवश्यकता अस्ति इति अतः तम् इत्युक्ते भृगुम् उद्दिश्य होवाच पिता इतोपि एवं वदति एतो वै इत्युक्ते यतः इत्युक्ते यस्मात् परब्रह्मणः परब्रह्मस्थानात् इमानि भूतानि जायन्ते वयम् इदानीं यत् पठितवन्तः एतानि सर्वाणि अपि एकस्मात् सुप्रीं तत् स्थानात् आगतानि खलु अतः यतः एतानि जायन्ते एते यतः उद्भवन्ति जातानि इत्युक्ते उद्भूतानि येन इत्युक्ते यः परब्रह्म अस्ति तेन जीवन्ति केवलं जन्म एव न जीवनमपि तस्य कारणादेव तेषां जीवनम् अस्ति परब्रह्मणः पर्यवेक्षणे सन्ति इति कारणादेव एतेषां सर्वेषां जीवः अस्ति जीवन्ति इत्युक्ते प्राणं तत्र प्राणान् धरन्ति यत् परब्रह्म प्रयन्ति इत्युक्ते प्राप्नुवन्ति यस्मात् प्रभवन्ति इत्युक्ते जन्म प्राप्नुवन्ति यस्मात् पोषणं प्राप्नुवन्ति यत् प्राप्तुं प्रयत्नं कुर्वन्ति तत्र अभिसंविशन्ति इत्युक्ते तत्र इतोपि गाढं वदति संविशति इत्युक्ते सम्यक् प्रवेशं कुर्वन्ति तस्मिन् प्रवेशनम् इत्युक्ते किं साक्षात् स्वयं ब्रह्मस्वरूपः स्वरूपं भवति अहं ब्रह्मास्मि इति वयम् अस्माकं वेदवाक्यम् अस्ति खलु अहं ब्रह्म इत्युक्ते कथं वदति
यदि ब्रह्मस्थानं प्राप्नोति तत्र निवसति तर्हि सः एव ब्रह्मा अपि भवति। तत् ब्रह्म विजिज्ञासस्व इत्युक्ते ज्ञातव्यः विषयः। अतः भवतः गोल् ध्येयः सः भवतु इति वदति। ततः तत् ज्ञात्वा ततः अन्नादीनां द्वारा तत् ज्ञानं प्राप्नोतु। कथम् इत्युक्ते तत् ब्रह्मेति उक्तवान्। अतः अन्नमपि ब्रह्म इति एव चिन्तनीयं। किमर्थम् इत्युक्ते यदि अन्नस्य प्राप्तिः इत्युक्ते शरीरस्य प्राप्तिः अस्ति चेदेव किल किमपि कर्तुं शक्यते। शरीरम् आवश्यकं, प्राणः आवश्यकं, मनः भवतु, चक्षुः आवश्यकं, नेत्रं, श्रोत्रं, कर्णः आवश्यकं, तत्र वाक् आवश्यकम्, एतत् सर्वम् आवश्यकं खलु। एतत् सर्वं तस्य कृते उपयोगं करोतु। तस्य साधनानि एतानि सर्वाणि इति जानातु इति सः उक्तवान्। अतः वदति ब्रह्मेति सः भृगुः तपः अतप्येत। तपः कृतवान् सः भृगुः, तपः तप्त्वा इत्युक्ते पिता यत् उक्तवान् तथा ज्ञानार्थं तत् ज्ञातुं तत् ज्ञानं सम्पादयितुं गम्भीरेण तत्र पुत्रः भृगुः तपः आरब्धवान्। तपः तप्त्वा इत्युक्ते सः तपः कृतवान्, कृत्वा तत् विषये एव ज्ञानेन आलोचयन् अस्ति इति प्रथमः अनुवाकः। आरम्भे किमुक्तवान्? ब्रह्मविद्यां पाठयतु इति पुत्रः पृष्टवान्। तत्र ब्रह्मविद्यां प्राप्तुं साधनानि एतानि इति उक्तवान्। तत्र अन्नं, प्राणः, मनः, चक्षुः, श्रोत्रं, वाक् एतत् सर्वम् इति। अतः एतानि साधनानि इति जानातु इति। इत्युक्ते एतत् सर्वं तिरस्कृत्य गमनं सर्वदा नास्ति। अतः तस्मिन् मार्गे पिता पुत्रः गम्भीरेण प्रयत्नम् आरब्धवान्। तपः तप्तवान्, तपः तप्त्वा ज्ञानस्य विषये विचारयन् अस्ति इति प्रथमः अनुवाकः। स्वस्ति।